നമസ്തേ പ്രിയ പ്രേക്ഷകാः അത്ര ശ്രീമദ വേദവ്യാസേന വിരചിതായാः ശ്രീമദ് ഭഗവദ്ഗീതായാः ധ്യാനയോഗമിതി षष्ठतम अध्यायात् समुद्धृतः पञ्चस्त्रिंशत्तम श्लोकः अहमत्र पठामि। श्री भगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अथ श्लोकस्य पदच्छेदः असंशयं महाबाहो मनः दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अथ अन्वयः हे महाबाहो कौन्तेय मनः दुर्निग्रहं चलम् असंशयं तु अभ्यासेन वैराग्येण च गृह्यते। अनन्तरम् आशयश्च भगवान् इत्थमुवाच भो महापराक्रमशालिन् अर्जुन मनः अतिचञ्चलम् अस्य नियन्त्रणम् अतिदुष्करं च भवतीति विषये संशयः नास्ति। तथापि दृढाभ्यासेन विषयेषु अनासक्तिना च मनोनियन्त्रणं कर्तुं शक्यते इति श्लोकस्य आशयः। धन्यवादः।